ॐ गणपतये नमः श्रीगुरुभ्यो नमः அனைவருக்கும் நமஸ்காரம் இன்று சங்கடகர சதுர்த்தி முழு முதற் கடவுளான விநாயகருக்கு உகந்த நாளான இந்த சங்கடகர சதுர்த்தியில் விரதம் இருந்து சந்திரோதயத்திற்கு பின் விநாயகரை வழிபாடு செய்பவர்கள் வாழ்க்கையில் நல்ல நிலையை அடைவார்கள் அவர்களது சங்கடங்கள் எல்லாம் தீரும் என்பதில் எந்த சந்தேகமும் இல்லை நாம் இந்த நன்னாள்ல மிக மிக சக்தி வாய்ந்த ஏகாட்சர கணபதி கவச்சம் பாராயணம் செய்யலாம் இந்த கவச்சம் மகேஸ்வரன் பார்வதிக்கு கூறுவது போல அமைந்துள்ளது இதை சொல்வதால் அனைத்து சங்கடங்களும் விரைவில் நீங்கிடும் மன விருப்பங்கள் அனைத்தும் பூர்த்தியாகும் கிரக தோஷங்கள் பீடைகள் அனைத்தும் விலகும் துர்சக்திகளால் ஏற்படும் பயம் தீராத நோய்கள் அனைத்தும் விரைவில் நீங்கும் அப்படின்னு இந்த ஸ்லோகத்துல சொல்லப்பட்டிருக்கு நாம இப்போ அதிசக்தி வாய்ந்த ஏகாட்சர் கணபதி கவச்சம் பார்க்கலாம் ஏகாட்சர் கணபதி கவச்சம் திரைலோக்கிய மோகன கவச்சம் ஸ்ரீ கணேசாய நமக नमस्तस्मै गणेशाय सर्वविघ्नविनाशिने कार्यारम्भेषु सर्वेषु पूजितो यः सुरैरपि पार्वत्युवाच भगवन् देवदेवेश लोकानुग्रहकारकः इदानीं श्रोतुमिच्छामि कवचं यत्प्रकाशितम् एकाक्षरस्य मन्त्रस्य त्वया प्रीतेन चेतसा वदैतद्विधिवदेव यदि ते वल्लभास्म्यहम् ईश्वर उवाच शृणुदेवि प्रवक्ष्यामि न केयम् ते ध्रुवम् एकाक्षरस्य मन्त्रस्य कवचं सर्वकामदं यस्य स्मरणमात्रेण न विघ्नाः प्रभवन्ति हि त्रिकालमेककालं वा ये पठन्ति सदा नराः तेषां क्वापि भयं नास्ति सङ्ग्रामे सङ्कटे गिरौ भूतवेतालरक्षोभिर्ग्रहैश्चापि न बाध्यते इदम् कवचमज्ञात्वा योजपेद्गणनायकम् न च सिद्धिमाप्नोति मूढो वर्षशतैरपि अघोरो मे यथा मन्त्रो मन्त्राणामुत्तमोत्तमः ततेदं कवचम् देवि दुर्लभम्बुविमानवैः गोपनीयं प्रयत्नेन नाजेयम् यस्य कस्यचित् तव प्रीत्या महेशाणि कवचम् कथ्यतेऽद्भुतम् एकाक्षरस्य मन्त्रस्य गणकश्च शिरीरितः त्रिष्टुप्छन्दस्तु विघ्नेशो देवता परिकीर्तिता गम्भीजम् शक्तिरोङ्कारक सर्वकामार्थसिद्धये सर्वविघ्नविनाशाय विनियोगस्तु कीर्तितः ध्यानम् रक्ताम्बोजस्वरूपम् लसरुणसरोजादिरूढं त्रिनेत्रं। पाशं चैवाङ्कुशं वा वरदमभयदं बाहुबिर्धारयन्तम् शक्त्या गजास्यं गजास्यम् पृथुतरजठरम् नागयज्ञोपवीतं देवं चन्द्रार्धचूडम् सकलभयकरम् विघ्नराजं नमामि अथ कवचम् गणेशो मे शिरः पातु बालं पातु गजाननः नेत्रे गणपतिः पातु गजकर्णश्रुति मम कपोलौ गणनातस्तु ग्राणं गन्धर्वपूजितः मुखम् मे सुमुखः पातु चिबुकं गिरिजासुतः जिह्वां पातु गणक्रीडो दन्तान् रक्षतु दुर्मुखः वाचं विनायकः पातु कष्टं पातु, पातु, पातु महोत्कटः स्कन्दौ पातु गजस्कन्दौ बाहू मे विघ्ननाशनः हस्तौ रक्षतु हेरम्बो वक्षः पातु महाबलः हृदयं मे गणपतिर् उदरं मे महोदरः नाभिगम्भीरहृदयः पृष्ठं पातु सुरप्रियः कटिं मे विकटः पातु गुह्यं मे गुहपूजितः ऊरु मे पातु कौमारं जानुनी च गणाधिपः जङ्गे गजप्रदः पातु गुल्पौ मे दुर्जटिप्रियः चरणौ दुर्जयः पातु साङ्गं गणनायकः आमोदो मे ग्रतः पातु प्रमोदः पातु पृष्ठतः दक्षिणे पातु सिद्धीशो वामे विघ्नदरार्चितः प्राच्यां रक्षतु मां नित्यं चिन्तामणिविनायकः आग्नेयां वक्रतुण्डो मे दक्षिणस्यामुमासुतः नैरृत्यां सर्वविघ्नेशः पातु नित्यं गणेश्वरः प्रतीच्यां सिद्धिदः पातु वायव्यं गजकर्णकः कौबेर्यां सर्वसिद्धीशो ईशान्यामीशनन्दनक ऊर्ध्वं विनायकः पातु अधो मूषकवाकनक दिवा गोक्षीरधवलः पातु नित्यं गजाननक रात्रौ पातु गणक्रीडस्सन्ध्योऽसुरवन्दितः पाशाङ्कुशाभयकरः सर्वतः पातु मां सदा ग्रहभूतपिशाचेभ्यः पातु नित्यं गजाननः सत्त्वं रजस्तमोवाचं बुद्धिं ज्ञानं स्मृतिं दयां धर्मचतुर्विधं लक्ष्मीं लज्जां कीर्तिं कुलं वपुः धनं दान्यं गृहं दारान् पुत्रान् पौत्रान् सखींस्तथा एकदन्तोऽवतु श्रीमान् सर्वतः आत्मजह सिद्धिद कीर्तिद देवी प्रपटे नियत शुचि एक कालम द्विकालम वा त्रिकालम वापि भक्ति तह न तस्य दुर्लभम् किञ्चित् त्रिषु लोकेषु विद्यते सर्वपापविनिर्मुक्तो जायते भुवि मानवः यं यम् कामयते नित्यम् सुदुर्लभमनोरथम् तं तम् प्राप्नोति सकलम् षण्मासा संशयः मोहनस्तम्बनाकर्षमारणोच्चाटनम् वशम् स्मरणादेव जायन्ते नात्र कार्याविचारणा सर्वविघ्नहरम् देवं। ग्रहपीडानिवारणम् सर्वशत्रुक्षयकरम् सर्वापत्तिनिवारणम् धृत्वेदम् कवचम् देवि योजपेन्मन्त्रमुत्तमम् न स कदाचिदपि कुत्रचित् भूर्जे लिखित्वा विधिवद्दारयेद्यो नरः शुचिः एकबाहो शिरः कण्ठे पूजयित्वा गणाधिपम् एकाक्षरस्य मन्त्रस्य कवचं देवि दुर्लभम् योदारयेन्म केशाणि न विघ्नैरभिभूयते गणेशहृदयम् नाम कवचं सर्वसिद्धिदं पठेद्वा पाठयेद्वापि तस्य सिद्धिः करे स्थिता न प्रकाश्यम् महेशाणि कवचम् यत्र कुत्रचित् दातव्यं भक्तियुक्ताय गुरुदेवपराय च इति श्रीरुद्रयामली एकाक्षरगणपतिकवचम् अथवा त्रैलोक्यमोहनकवचम् सम्पूर्णम् श्रीगुरुभ्यो नमः